Harihi Om Sri Gurubhyo Namaha. These slokas are recorded by separating the stanza word by word for easy learning. Please share your feedback in the comment. Kindly subscribe and share with others. Om Namo Bhagavate Vasudevaya. Om Namo Narayanaya. Sloka 2. Hey Lord, this job you started was a perfect preparation for the great work ahead. O Lord of Guruvayur, you were born to protect the earth and its beings, and taking care of cows was the first step in that mission. இரண்டாவது ஸ்லோகம். இறைவா, நீ செய்த இந்த பணி உன் முக்கியமான இலக்குக்கு சரியான ஆரம்பமாக இருந்தது. குருவாயூரப்பா, நீ பிறந்தது இந்த பூமியையும் மக்களையும் பாதுகாக்க, பசுக்களை மேய்ப்பது அந்த பணிக்கான முதல் படியாக இருந்தது. श्रीमन्नारायणीयं दशकं 53 श्लोका 2 उपक्रमस्य अनुगुण एव अनुगुणैव सा इयं सेयम् उपक्रमस्यानुगुणैव सेयम् मरुत्पुराधीश तव प्रवृत्तिः मरुत्पुराधीश तव प्रवृत्तिः उपक्रमस्यानुगुणैव सेयं मरुत्पुराधीश तव प्रवृत्तिः उपक्रमस्यानुगुणैव सेयं मरुत्पुराधीश तव प्रवृत्तिः उपक्रमस्यानुगुणैव सेयं मरुत्पुराधीश तव प्रवृत्तिः गोत्र परित्राण कृते कृतेवतीर्णः गोत्रापरित्राणकृतेवतीर्णः तदैव देव देवारमथाः तदा यत् तदैव देवारमथास्तदा यत् गोत्रापरित्राणकृतेवतीर्णः तदेव देवारमथास्तदा यत् गोत्रापरित्राणकृतेवतीर्णः तदेव देवारमथास्तदा यत् गोत्रापरित्राणकृतेवतीर्णः तदेव देवारमथास्तदा यत् गोत्रापरित्राणकृतेवतीर्णः तदेव देवारमथास्तदा यत् उपक्रमस्यानुगुणैव सेयं मरुत्पुराधीश तव प्रवृत्तिः गोत्रापरित्राणकृतेवतीर्णः तदेव देवारमथास्तदा यत् उपक्रमस्यानुगुणैव सेयं मरुत्पुराधीश तव प्रवृत्तिः गोत्रापरित्राणकृतेवतीर्णः तदेव देवारमथास्तदा यत् उपक्रमस्यानुगुणैव सेयं मरुत्पुराधीश तव प्रवृत्तिः गोत्रापरित्राणकृतेवतीर्णः तदेव देवारमथास्तदा यत् उपक्रमस्यानुगुणैव सेयं मरुत्पुराधीश
मरुत्पुराधीश तव प्रवृत्तिः गोत्रापरित्राणकृतेऽवतीर्णः तदेव देवारमथास्तदा यत् उपक्रमस्यानुगुणैव सेयं मरुत्पुराधीश तव प्रवृत्तिः गोत्रापरित्राणकृतेऽवतीर्णः तदेव देवारमथास्तदा यत् उपक्रमस्यानुगुणैव सेयं मरुत्पुराधीश तव प्रवृत्तिः गोत्रापरित्राणकृतेऽवतीर्णः तदेव देवारमथास्तदा यत्